नित्यानन्दम् परमसुखदम् केवलम् ज्ञानमूर्तिम् विश्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम् एकम् नित्यम् विमलमचलम् सर्वधि साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुन्तम् नमामि श्रीसमुञ्चितमव्ययम् परमप्रकाशमगोचरम् भेदवचितमप्रमेयमनन्तमाद्यमकल्मषम् निर्मलम् निगमान्तमद्वयमप्रतक्यमबोधकम् प्रातरेवहिमानसान्तरभावय गुरुपादुक न्दिन्दुकलात्मकम् दशनादभेदविनोदकम् मन्त्रराजविराजितम् निजमण्डलान्तर्भासितम् पञ्चवर्णमखण्डमद्भुतमादिकारणमच्युतम् प्रातरेव हिमानसान्तरभावयेत् गुरुपादुका <coughs>

बुद्धिरूपमबोद्धिकम् त्रितयैककूटनिवासिनम् निश्चलम् निखिलप्रकाशकनिर्मलम् निजमूलकम् पश्चिमान्तरखेलनम् निजशुद्धसंयमिगोचरम् प्रातरेव हिमानसान्तरभावयेद्गुरुपादुका हृद्गतम् <coughs> विमलम् मनोज्ञविभासितम् परमाणुकम् नीलमाध्यसुनीलसन्निभमादिबिन्दुनिजांशुकम् सूक्ष्मकर्णिकमाध्यमास्थितवेद्युदादिविभासितम् प्रातरेव हि मानसान्तरभावयेद्गुरुपादुका पञ्च समस्त धर्म पञ्चकोषगुणत्रयादिसमस्तधर्मविलक्षणम् प्रातरेवहिमानसान्तरभावयेद्गुरुपादुका पञ्चमूद्रसुलक्षदर्शनभावमात्रनिरूपणम् विद्युदादिधगद्विरुचिर्विनोदविवधनम् चिन्मुखान्तरवर्तिनम् विलसद्विलासममायकम् प्रातरेवहिमानसान्तद्भावय गुरुपादुकाम् पञ्चवर्णरुचिर्विचित्रविशोद्धतत्वविचारणम् चन्द्रसूर्यचिदग्निमण्डलमण्डितम् घनचिन्मयम् चित्कला परिपूर्णमन्तरचित्समाधिनिरीक्षणम् प्रातरेव हिमानसान्तरभावये गुरुपादुका हंसचारमखण्डनादमनेकवर्णमरूपकम् शब्दजालमयम् चराचरजन्तु देहनिवासिनम् चक्रराचमनाहतोद्भवमेकवर्णमतः रादर वहीमान सांतर भावय कृप पादक जन्म जन जन्म कर्म विलीन कारण हेतु भूतम बोधकं जन्म कर्म निवारकं रुचि पूरकं भवतारकं नाम रूप विवर्जितं निज नायकं दायकम् प्रातरेव हिमानसान्तरभावयेद्गुरुपादुका तप्तकाञ्चन दीप्यमानमहाणुमात्रमरूपकम् चन्द्रिकान्तरतारकैरवमोज्वलम् परमास्पदम् नीलनीरदमध्यमस्थितविद्युदादिविभासितम् प्रातरवहिमानसान्तरभावयद्गुरुपादुकाम् स्थूलसूक्ष्मसहकारणान्तरखेलनम् परिपालनम्

श्री श्रीसद्गुरुपादुकास्तवम् सम्पूर्णम्